सर्वेभ्यो नमो नमः। ओम नमो भगवते वासुदेवाय। आइए आज हम चतुर्थ अध्याय में श्रीमद् भागवत महात्म्य मूल पाठ में प्रवेश करेंगे। आइए प्रारंभ करते हैं। सभी को जय श्री राधे, जय श्री राधे कृष्णा। चतुर्थोऽध्यायः। सूत उवाच अथ वैष्णवचित्तेषु दृष्ट्वा भक्तिमलौकिकीं निजलोकं परित्यज्य भगवान् भक्तवत्सलः वनमाली घनश्यामः पीतवासा मनोहरः कांची कलापरुचिरो लसन्मुकुट कुण्डलः त्रिभंगललितश्चारु कौस्तुभेन विराजितः कोटिमन्मथ लावण्यो हरिचंदन चर्चितः परमानंद चिन्मूर्ति मधुरो मुरलीधरः आविवेश स्वभक्तानां हृदयान्यमलानि च वैकुण्ठवासिनो ये च वैष्णवा उद्धवादयः तत्कथा श्रवणार्थं ते गूढरूपेण संस्थिताः तदा जय जया रावो रसपुष्टिरलौकिकी चूडप्रसूनवृष्टिश्च मुहुशङ्खरवोऽप्यभूत् तत्सभा संस्थितानां च देहगेहात्मविस्मृतिः दृष्ट्वा च तन्मयावस्थां नारदो वाक्यमब्रवीत् अलौकिकोऽयं महिमा मुनीश्वराः सप्ताहजन्योऽद्य विलोकितो मया मूढाः सठाये पशुपक्षिणोऽत्र सर्वेऽपि निष्पापतमा भवन्ति अतो नृलोके ननु नास्ति किंचित् चित्तस्य शोधाय कलौ पवित्रम् अघौघविध्वंसकरं तथैव कथा समानं भुवि नास्ति चान्यत् के विशुध्यन्ति वदन्तु मह्यम् सप्ताहयज्ञेन कथामयेन कृपालुभिर्लोकहितं विचार्यं प्रकाशितः कोऽपि नवीन मार्गः कुमारा ऊचुः ये मानवाः पापकृतस्तु सर्वदा सदा दुराचाररता विमार्गगाः क्रोधात्
यज्ञेन कलौ पुनन्ति ते। सत्येन हीनाः पितृमातृदूषकास्तृष्णाकुलाश्च श्रमधर्मवर्जिताः ये दाम्भिकामत्सरिणोऽपि हिंसकाः सप्ताहयज्ञेन कलौ पुनन्ति ते। पञ्चोग्रपापाश्छलछध्वकारिणः क्रूराः पिशाचा इव निर्दयाश्च ये ब्रह्म स्वपुष्टा व्यभिचारकारिणः सप्ताहयज्ञेन कलौ पुनन्ति ते। कायेन वाचा मनसापि पातकम् नित्यं प्रकुर्वन्ति शठाहठेन ये परस्वपुष्टा मलिना दुराशयाः सप्ताह यज्ञेन कलौ पुनन्ति ते। अत्र ते कीर्तयिष्याम इतिहासं पुरातनं यस्य श्रवणमात्रेण पापहानिः प्रजायते। तुंगभद्रातटे पूर्वं भूत्पत्तनमुत्तमं यत्र वर्णाः स्वधर्मेण सत्य सत्कर्म तत्पराः। आत्मदेवः पुरे तस्मिन् सर्ववेद विशारदः स्रोतस्मार्तेषु निष्णातो द्वितीय इव भास्करः। भिक्षुको विद्वान् लोके तत्प्रिया धुन्धुली स्मृता स्ववाक्य स्थापिका नित्यं सुंदरी सुकुलोद्भवा। लोकवार्तारता क्रूरा प्रायशो बहुजल्पिका सूरा च गृहकृत्येषु कृपणा कलह प्रिया। एवं निवसतो प्रेम्णा दम्पत्यो रममाणयोः अर्था कामस्तयोराशन् न सुखाय गृहादिकम्। पश्चाद्धर्माः समारब्धास्ताभ्यां सन्तानहेतवे गोभूहिरण्यवासांसि दीनेभ्यो यक्षता सदा। धनार्थं धर्ममार्गेण ताभ्यां नीतं तथापि च न पुत्रो नापि वा पुत्री ततश्चिन्तातुरो भृशम्। एकदा सद्यो दुःखात् गृहं त्यक्त्वा वनं गतः। मध्याह्ने त्रसितो जातस्तडागं समुपेयिवान् पीत्वा जलं निषण्णस्तु प्रजा दुःखेन कर्षितः। मुहूर्तादपि तत्रैव सन्न्यासी कश्चिदागतः
दृष्ट्वा पीतजलं तं तु विप्रो यातस्तदन्तिकम् नत्वा च पादयोस्तस्य निःश्वसन् संस्थितः पुरः। यतिरुवाच कथं रोदिषि विप्र त्वं का ते चिन्तावलीयसि वद त्वं सत्वरं मह्यं स्वस्य दुःखस्य कारणं। ब्राह्मण उवाच किं ब्रवीमीर्षे दुःखं पूर्वपापेन सञ्चितं मदीयाः पूर्वजास्तोऽयं कवोष्णमुपभुञ्जते मदत्तं नैव गृह्णन्ते प्रीत्या देवा द्विजातयः प्रजा दुःखेन शून्योऽहं प्राणान् त्यक्तुमिहागतः। दिग्जीवितं प्रजाहीनं दिग्गृहं च प्रजां विना दिग्धनं चानपत्यस्य दिक्कुलं सन्ततिं विना। पाल्यते या मया धेनुः सा वन्ध्या सर्वथा भवेत् यो मया रोपितो वृक्षः सोऽपि बन्ध्यत्वमाश्रयेत्। यत्फलं मद्गृहायातं तच्च शीघ्रं विनश्यति निर्भाग्यस्यानपत्यस्य किमतो जीवितेन मे। इत्युक्त्वा रुरोदोच्चैस्तत्त्वाश्वं दुःखपीडितः तदा तस्य यतेश्चित्ते करुणाभूद्गरीयसी। तद्भालाक्षरमालां च वाचयामाश योगवान् सर्वं ज्ञात्वा यतिः पश्चात् विप्रमुचे सविस्तरम्। यतिरुवाच मुञ्चाज्ञानं प्रजारूपं बलिष्ठा कर्मणो गतिः विवेकं तु समासाद्य त्यज संसारवासनाम्। शृणु विप्र मया तेद्य प्रारब्धं तु विलोकितम् सप्तजन्मावधि तव पुत्रो नैव च संततेः सगरो दुःख मवापाङ्गः पुरा तथा रेमुञ्चाद्य कुटुम्बाशां संन्यासे सर्वथा सुखम्। ब्राह्मण उवाच विवेकेन भवेत् किं मे पुत्रं देहि बलादपि नो चेत्यजाम्यहं प्राणांस्त्वदग्रे शोकमूर्छितः। पुत्रायिषु कहीनोऽयं संन्यासः शुष्क एव हि गृहस्थः सरसो लोके पुत्रपौत्र समन्वितः। इति विप्राग्रहं दृष्ट्वा प्राब्रवीत् स तपोधनः
चित्रकेतुर्गतः कष्टं विधिलेख निमार्जनात् न यास्यसि सुखं पुत्रा यथा दैव हतोद्यमः अतो हठेन युक्तोऽसि यार्थिनं किं वदाम्यहम् तस्या गृहं समालोक्य फलमेकं स दत्तवान् इदं भक्षय पत्न्या त्वं ततः पुत्रो भविष्यति। सत्यं शौचं दयादान नेकभक्तं तु भोजनं वर्षावधि स्त्रिया कार्यं तेन पुत्रोऽति निर्मलः। एवमुक्त्वा ययौ योगी विप्रस्तु गृहमागतः पत्न्याः पाणौ फलं दत्त्वा स्वयं यातस्तु कुत्रचित्। तरुणी कुटिला तस्य सख्यग्रे चरुरोदः अहो चिन्ता ममोत्पन्ना फलं चाहं न भक्षये। फलभक्षेण गर्भः स्यात् गर्भेणोदरवृद्धिता स्वल्पभक्षं ततो शक्तिर्गृहकार्यं कथं भवेत्। दैवाद्धाटी व्रजेत् ग्रामे पलायेत् गर्भिणी कथं शुकवन्नी वसेत् गर्भस्तं कुक्षे कथमुत्सृजेत्। तिर्यक्चेदागतो गर्भस्तदा मे मरणं भवेत् प्रसूतौ दारुणं दुःखं सुकुमारी कथं सये। मंदायां मयि सर्वस्वं ननान्दा संहरेत् तदा सत्यशौचादिनियमो दुराराध्यः सदृश्यते। लालने पालने दुःखं प्रसूतायाश्च वर्तते वन्ध्या वा विधवा नारी सुखिनी चेति मे मतिः। एवं कुतर्कयोगेन तत्फलं नैव भक्षितं पत्या पृष्टं फलं भुक्तं चेति तयेरितम्। एकदा भगिनी तस्या तद्गृहं स्वेच्छया गता तदग्रे कथितं सर्वं चिन्तेयं वहति मे। दुर्बला तेन दुःखेन ह्यनुजे करवाणि किं सा ब्रवीन् मम गर्भोऽस्ति तं दास्यामि प्रसूतिता। तावत्कालं सगर्भेव गुप्तातिष्ठ गृहे सुखं वित्तं त्वं मत्पतेर्यक्ष स ते दास्यति बालकम्। षाण्मासिको मृतो बाल इति लोको वदिष्यति तं बालं पोषयिष्यामि नित्यमागत्य ते गृहे। फलमर्पयध्येन वै त्वं परीक्षार्थं तु साम्प्रतं
तत्तदाचरितं सर्वं तथैव सुवी तथैव स्त्री स्वभावतः अथ कालेन सा नारी प्रसूता बालकं तदा आनीय जनको बालं रहस्ये धुलीं ददौ तया च कथितं भर्त्रे प्रसूतः सुखमर्भक लोकस्य सुखमुत्पन्न मात्मदेव प्रचोदयात् ददौ दानं द्विजातिभ्यो जातकर्म विधाय च गीतवादित्रभूषो भू तद्वारे मङ्गलं बहु भर्तुरग्रे ब्रवीत् वाक्यं स्तन्यं नास्ति कुचे मम अन्यस्तस्तन्येन निर्दुग्धा कथं पुष्णामि बालकम् मत्स्वसुश्च प्रसूताय मृतो बालस्तु वर्तते तामाकार्य गृहे रक्ष सातेर्भं पोषयिष्यति पतिना तत्कृतं सर्वं पुत्ररक्षणहेतवे पुत्रस्य धुन्धुकारीति नाममात्रा प्रतिष्ठितं त्रिमासे निर्गते चात साधेनुः सुषुवेर्भकं सर्वाङ्गसुन्दरं दिव्यं निर्मलं कनकप्रभं दृष्ट्वा प्रसन्नो विप्रस्तु संस्कारान् स्वयमादधे मत्वाश्चर्यं जनाः सर्वे विधिया विद्रीक्षार्थं समागताः भाग्योदयोऽधुना जात आत्मदेवस्य पश्यत धेन्वा बालः प्रसूतस्तु देवरूपीति कौतुकम् न ज्ञातं तत्रस्यं तो केनापि विधियोगतः गोकर्णं तं सुतं दृष्ट्वा गोकर्णं नाम चाकरोत् कियत्कालेन तौ जातौ तरुणौ तनया बुभौ गोकर्णः पंडितो ज्ञानी धुन्धुकारी महाखलः स्नान शौच क्रियाहीनो दुर्भक्षी क्रोधवर्धितः दुष्परिग्रहकर्ता च शवहस्ते न भोजनम् चौरः सर्वजनद्वेषी परवेश्म प्रदीपकः लालनायार्भकान् धृत्वा सद्यः कूपे न्यपातयत् हिंसकः शस्त्रधारी च दीनान्धानां प्रपीडकः चाण्डालाभिरतो नित्यं पाशहस्तः स्वसङ्गतः तेन वेश्याकुसङ्गेन पित्र्यं वित्तं तु नाशितम् एकदा पितरौ ताड्य पात्राणि स्वयमाहरत् तत्पिता कृपणः प्रोच्चैर्धनहीनो रुरोधः वन्द्यत्वं तु समीचीनं
कुपुत्रो दुःखदायकः क्व तिष्ठामि क्व गच्छामि को मे दुःखं व्यपोहयेत् प्राणांस्त्यजामि दुःखेन हा कष्टं मम संस्थितम् तदानीं तु समागत्य गोकर्णो ज्ञानसंयुतः बोधयामास जनकं वैराग्यं परिदर्शयन् असारः खलु संसारो दुःखरूपी विमोहका श्रुता कस्य धनं कस्य स्नेहबान् निशम् न चेन्द्रस्य सुखं किञ्चिन् न सुखं चक्रवर्तिनः सुखमस्ति विरक्तस्य मुनेरेकान्तजीविनः मुञ्चा ज्ञानं प्रजारूपं मोहतो नरके गतिः निपतिष्यति देहोऽयं सर्वं त्यक्त्वा वनं व्रज तद्वाक्यं तु समाकर्ण्य गन्तुकामः पिता ब्रवीत् किं कर्तव्यं वने तात तत्त्वं वद सविस्तरम् अंधकूपे स्नेहपाशे बद्धा पंगुरहं सठः कर्मणा पतितो नूनं मामोद्धर दयानिधे गोकर्ण उवाच देहेस्तिमान् सरुधिरे भीमतं त्यजत्वं जायाश्रुतादिषु सदा ममतां विमुञ्च पश्यानिशं जगदिदं क्षणभङ्गनिष्ठं वैराग्य रागरसिको भवभक्तिनिष्ठः धर्मं भजस्व सततं त्यज लोकधर्मान् सेवस्व साधुपुरुषान् जहि कामतृष्णाम् अन्यस्य दोषगुणचिन्तनमासु मुक्त्वा सेवा कथारसमहो नितरां पिबत्वम् एवं सुतोक्तिवशतोऽपि गृहं विहाय यातो वनं स्थिरमतिर्गतषष्टिवर्षः युक्तो हरेरनुदिनं परिचर्ययाशौ श्रीकृष्णमापनियतं दशमस्य पाठः श्रीकृष्णमापनियतं दशमस्य पाठः श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये विप्रमोक्षो नाम चतुर्थः। ओम नमो भगवते वासुदेवाय।